शिवा वह्निजाया सदा यज्ञं पातु कर्म स्वधा पुनः। अरण्ये विजने पातु दुर्गा देवी रणे वने। जले पातु जगन्माता देवी त्रिभुवनेश्वरी। इत्येवं कवचं देवे दुर्ज्ञेयं राजमोहनं। जपेन्मन्त्रं क्षितितले वश्यं याते महीपते। पूजया वरया भक्त्या क्रियया च विनाशिवे। केवलं जपमात्रेण सिद्ध्यत्येव न संशय। या पृच्छा ते निगदिता कथिता वरवर्णिने। इदानीं देवदेवेशे किं भूय श्रोतुमिच्छसि। इति मुण्डमालातन्त्रे श्रीदुर्गाकवचं सम्पूर्णम्।